श्रीमद्भागवत महापुराणं तृतीयस्कन्धः अथ पञ्चदशोऽध्यायः மூன்றாவது ஸ்கந்தம் 15வது அத்தியாயம் சனகாதிகள் ஜெய விஜயர்களை சபித்தல். மைத்ரேய உவாச்ச பிரஜாபத்யம் து தத்தேஜः பரதேஜோஹனம் திதிः ददार वर्षाणि शतं संगमानाशुरार्धनात् लोके तेन हता लोके लोकपालाः तौजसः न्यवेदयन् विश्वसृजे वान्तव्यतिकरं दिशां देवाऊचुः तम एतद्विभो वेत संविघ्नायद्वयं भृशं न ह्यव्यक्तं भगवतः कालेनास्पृष्टवर्त्मनः देवदेव जगद्धातर्लोकनाथशिखामणे परेषाम् अपरेषां त्वं भूतानाम् असि भाववेत् नमो विज्ञानवीर्याय माययेदमुपेयुषे गृहीतगुणभेदाय नमस्ते व्यक्तयोनये ये त्वानन्येन भावेन भावयन्त्यात्मभावनम् आत्मनि प्रोतभुवनं परं सदसदात्मकं तेषां सुपक्वयोगानां जितस्वासेन्द्रियात्मनां लब्धयुष्मत्प्रसादानां न कुतश्चित् पराभवः यस्य वाचा प्रजाः सर्वा गावस्तन्त्येव यन्त्रिताः हरन्ति बलिमायत्तास्तस्मै मुख्याय ते नमः सत्वं विदत्स्व शम्भूमंस्तमसा लुप्तकर्मणाम् अदभ्रदयया दृष्ट्या आपन्नान् अर्हसीक्षितुम् एष देवदितेर्गर्भ ओजः काश्यपमर्पितं दिशस्तिमिरयन् सर्वा वर्धतेऽग्निरिवैधसी मैत्रेय उवाच सप्रकस्य महाबाहो भगवान् शब्दगोचरः प्रत्याचष्ट आत्मभूर्देवान् प्रीणन् रुचिरया गिरा ब्रह्मोवाच मानसा मे सुतायुष्मत् पूर्वजा सनकादयः चेरुर्विहाय सा लोकान् लोकेषु विगतस्पृहाः त एकदा भगवतो वैकुण्ठस्यामलात्मनः ययोर्वैकुण्ठनिलयं सर्वलोकनमस्कृतं वसन्ति यत्र पुरुषाः सर्वे वैकुण्ठमूर्तयः येन अनिमित्तनिमित्तेन धर्मेणाराधयन् हरिं यत्र चाद्यः पुमानास्ते भगवान् शब्दगोचरः सत्वं विष्टभ्य विरजं स्वानाम्नो मृडयन् वृषः यत्र नैश्रेयसं नाम मनं कामदुःखैर्द्रुमैः सर्वर्तुषीभिर्विभ्राजत् कैवल्यमिव मूर्तिमत् वैमानिकाः सललनाश्चरितानि यत्र गायन्ति लोकशमलक्षपणानि भर्तुः अन्तर्जलेनु विकसन् मधुमाधवीनां गन्धेन खण्डितदधियोऽप्य नीलं क्षिपन्तः पारावदान्यभृतसारसचक्रवाक दात्यूहहंससुखतित्रिबर्हिणाम्यः कोलाहलो विरमते चिरमात्रमुच्चैर्
ऋङ्गादिभे हरिकथामिव गायमाने मन्दारकुन्दकुरपोत्पलचम्पकार्न पुन्नागनागबगुलाम्बुजपारिजाताः गन्धेर्चिते तुलसिकाभरणेन तस्या यस्मिंस्तपस्सु मनसो बहुमानयन्ति यत्सङ्गुलं हरिपदान् अधिमात्रदृष्टैः वैदूर्यमारगतहेममयैर्विमानैः येषां बृहत्कटितटास्मितशोभिमुख्यः कृष्णात्मनां नरज आददुरुस्मयाद्यैः श्रीरूपिणी क्वणयति चरणारविन्दं लीलाम्बुजेन हरिसद्मणिमुक्तदोषा संलक्ष्यते स्फटिककुड्य उपेतहेम्नि सम्मार्जतीव यदनुग्रहणेऽन्ययत्नः वापीषु विद्रुमतटास्वमलामृताप्सु प्रेष्यान्विता निजवने तुलसीभिरीशम् अभ्यर्चति स्वलकमुन्न समीक्ष्य वक्त्रम् उच्चेशितं भगवतेत्यमदाङ्गयश्रीः यन्न व्रजन्त्यगभितो रचनानुवादात् शृण्वन्ति येऽन्यविषया कुगतामधिग्निः यास्तु श्रुता हतबकैर्नृभिरात्तसार्यास्तां क्षिपन्त्यशरणेषु तमस्सु हन्त येऽभ्यर्थितामपि च नो नृगतिं प्रपन्ना ज्ञानं च तत्त्वविषयं सह धर्म यत्र नाराधनं भगवतो वितरन्त्यमुष्य सम्मोहिता विततया बतमायया ते यच्च व्रजन्त्यनिमिषां वृषभानुवृत्त्या दूरे यमाह्युपरि न स्पृहणीयशीलाः भर्तुर्मितषु यशसः कथनानुराग वैक्लव्यबाष्पकलया पुलकीकृताङ्गाः तद्विश्वगुर्वधिकृतं भुवनैकवन्द्यं दिव्यं विचित्रविबुधाग्र्यविमानशोचिः आपुः परामुदमपूर्वमुपेत्य योग मायाबलेन मुनयस्तदतो विकुण्ठं तस्मिन्नतीत्य मुनयः षडसज्जमानाः कक्षाः समानवयसावत सप्तमायां देवावचक्षत गृहीतगतौ परार्घ्य केयूरकुण्डलकिरीटविडङ्कवेषौ मत्तद्विरेपवनमालिकया निवीतौ विन्यस्तयासितचतुष्टयबाहुमध्ये वक्त्रं भ्रुवाकुटिलया स्फुटनिर्गमाभ्यां रक्ते क्षणेन च मनाग्रभसं दधानौ द्वार्ये तयोर्निविविशोर्मिषतोरपृष्ट्वा पूर्वा यथा पुरटवज्रकपाटिकायाः सर्वत्र ते विषमया मुनयः स्वदृष्ट्या ये सञ्चरन्त्यविहता विगतापि शङ्काः तान् वीक्ष्य वातरशनांश्चतुरः कुमारान् वृद्धान् दशार्धवयसो विदितात्मतत्त्वान् वेत्रेण चास्कलयताम् अतदर्हणांस्तौ तेजो विहस्य भगवत्प्रतिकूलशीलौ ताभ्यां निषत्स्वनिमिषेषु निषिध्यमानाः स्वर्गत्तमाह्यपि हरे प्रतिहारपाभ्याम् ऊचुः सुहृत्तमधिद्रोक्षितभङ्गैषत् कामानुजेन सहसा तौ पप्लुताक्षाः
मुनयः ऊचुः को वामिहैत्य भगवत्परिचर्ययोचैः तद्धर्मिणां निवसतां विषमस्वभावः तस्मिन् प्रशान्तपुरुषे गदविग्रहे वां को वात्मवत्कुहकयो परिशङ्कनीयः न ह्यन्तरं भगवतीह समस्तकुक्षौ आत्मानमात्मनि नभो नभसीव धीराः पश्यन्ति यत्र युवयोऽसुरलिङ्गिनोः किं युत्पादितं ह्युदरभेति भयं यतोऽस्य तद्वाममुष्य परमस्य विकुण्ठभर्तुः कर्तुं प्रकृष्टमिह धीमहि मन्ददीप्यां लोकानितो व्रजतमन्तरभावदृष्ट्या पापीयशस्त्रय इमे रिपवोऽस्य यत्र तेषामितीरितम् उभौ अवधार्य घोरं तं ब्रह्मदण्डमनिवारणमस्त्रभूगैः सद्यो हरेरनुचरावुरुबिप्यतस्तत् पादग्रहावपततामतिकातरेण भूयात् गोणि भगवद्भिरकारिदण्डो योनौ हरेत सुरहेलनमप्यशेषं मावोऽनुतापकलया भगवत्स्मृतिघ्नो मोहो भवेदिह तु नौ व्रजतोरदोधः एवं तदैव भगवान् अरविन्दनाभः स्वानां विभूत्य सदधिक्रममार्यहृद्यः तस्मिन् ययौ परमहंसमहामुनीनाम् अन्वेषणीयचरणौ चलयन् सह श्रीः तं त्वागतं प्रतिहृतौ पैकं स्वबुम्बेस्ते चक्षताक्षविषयं स्वसमाधिभाग्यं हंसश्रियोर्व्यजनयो शिववायुलोलत् शुप्रादभद्रशशिकेशरसीकराम्भुम् कृत्स्नप्रसादसुमुखं स्पृहणीयधाम स्नेहावलोककलया हृदि संस्पृशन्तं श्यामे पृथावुरसि शोभितया श्रियाश्वः चूडामणिं सुभगयन्तमिवात्मधिष्ण्यं पीतांशुके प्रतुनिदम्बिनि विस्फुरन्त्या काञ्च्यालिभिर्विरुतया वनमालया च वल्गुप्रकोष्ठवलयं विनता सुतांसे विन्यस्तहस्तमितरेण गुणानमब्जम् विद्युत्क्षिपन्मकरकुण्डलमण्डनार्ह कण्ठस्थलोन्नसमुखं मणिमत्किरीटं दोर्दण्डषण्डविवरे हरतापरार्घ्य हारेण गन्तरगतेन च कौस्तुभेन अत्रोपसृष्टमिति चोस्मितमिन्दिरायाः स्वानां धिया विरचितं बहुसौष्ठवाढ्यं मह्यं भवस्य भवतां च भजन्तमङ्गं नेमुर्निरीक्ष्य न वितृप्तदृशो मुदाकैः तस्यारविन्दनयनस्य पदारविन्द किञ्जल्कमिश्रतुलसीमकरन्दवायुः अन्तर्गतस्वविवरेण चकार देशां संक्षोभमक्षरजुषामपि चित्ततन्मोहो இது ஒரு முக்கியமான ஸ்லோகம். தேவா அமுஷ்ய வதனாசிதபத்மகோஷ உத்வீக்ஷ்ய சுந்தரதராதரகுந்தஹாசம் लब्धाशिषः पुनरवेक्ष्य तदीयमङ्क्रे द्वन्द्वं न कारुणमणिश्रयणं निदध्युः पुंसां गतिं मृगयतामिह योगमार्गैः ध्यानास्पदं बहुमतं नयनाभिरामं पौष्णं वपुर्दर्शयानमनन्यसिद्धैः
औत्पत्तिकैः समगृह्णन् युतमष्टभोगैः कुमारावूचुः योऽन्तर्हितो हृदि गतोऽपि दुरात्मनां त्वं सोऽद्यैव नो नयनमूलम् अनन्तरार्धः यर्ह्येव कर्णविवरेण गुहां गतो नः पित्राणुवर्णितरः भवदुद्भवेन तं त्वां विधाम भगवन् परमात्मतत्त्वं सत्त्वेन सम्प्रतिरतिं रचयन्तमेषां यत्तेऽनुतापविदितैर्दृढभक्तियोगैः उद्क्रन्दयो हृदि विदुर्मुनयो विरागाः नात्यन्तिकं विगणयन्त्यपि ते प्रसादम् किन्तु अन्यद् अर्पितभयं ब्रुवन्नयैस्ते येङ्गत्वदङ्घ्रिशरणा भवतः कथायाः कीर्तन्यतीर्थयशसः कुशलारसज्ञाः कामं भवस्ववृजिनैर्निरयेषु नस्तात् चेतोऽलिवध्यति नुते पदयोरमेत वाचश्च नस्तुलसीवद्यदिदेङ्घ्रिशोभाः पूर्येत ते गुणगणैर्यदि कर्णरन्ध्रः प्रातुश्चकर्त यदि तं पुरुहूतरूपं तेनेश निर्वृतिमवापुरलं दृशो नः तस्माइदं भगवते नमयिद्विधेम यो नात्मनां दुरुदयो भगवान् प्रतीतः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे जयविजययोः सनकादिशापो नाम पञ्चदशोऽध्यायः। हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। श्रीकृष्णार्पणमस्तु। हरिः ओम्।